आदिमाते वेदमाते सर्वत्र व्यापिके नमोस्तुते ते तालुस्थ सदाधारा बिंदुस्था बिंदुमालिनी परात्परे नमोस्तुते कुकर्म कुसंग कुबुद्धि कुद्दृष्टिविनाशिनी चामुण्डे चण्डमुण्डमथने महिषासुरमर्दिनी नमोऽस्तु ते प्रातर्बाला च मध्याह्ने यौवनस्था भवेत्पुनः वृद्धा सायं भगवती महादेव्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्त नमस्त नमस् नमो नम आदिमाते वेदमाते सर्वत्र व्यापिके नन्ते श्री गायत्री नमोस्तुते तालुस्थ सदाधारा बिंदुस्था बिंदुमालिनी परात्परे वात्सल्यशक्ति अनसूये नमोऽस्तु ते कुकर्मकुसङ्गकुबुद्धि कुदृष्टिविनाशिनी चामुण्डे चण्डमुण्डमथने महिषासुरमर्दिनी नमोऽस्तु ते प्रातर्बाला च मध्याह्ने यौवनस्था भवेत्पुनः वृद्धा सायं भगवती महादेव्ये नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः